ओम स्वस्ति नो वृद्धस्रावाः स्वस्ति नूखा स्वस्ति नो अष्टानि स्वस्ति नो प्रियतपादिर्गादातुः शुभञ्जामानु पीराधे भोजगमायाः अग्निर्जिह्वा मानवाः सुराचासो विश्वेनु ृणुयाधायु सदमिन्नु शरदो अन्ति देव चतुराश्चतराचरसन्दो भवन्ति मान मर्यादायुरगन्तु आदित्यौरादितिरन्दरिक्षमादित्यर्माता सा पिता सा पुत्रः श्रीदेव आदितिः पञ्चजना आदितिर्जातामादितिर्जनुभ्रह्मो शान्तिरन्दरिक्षतु शान्तिः पृथिवी शान्तिराप शान्तिरोगादयः शान्तिः वानस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वकं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि यतो यतः शमीहसि ततो नो अभयं कुरु शमः कुरु प्रजाभ्यो भयन्नः पशुभ्यः विश्वानि देवसवितद्दुरितानि पराशुभा यद्भद्रं तन्नाशुभा ओं शांति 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 सुगान्धिर्भवतु ओं मानस्तो केदानाये मान आयुखि मानो गोमानो अस्मे कुरीरिका मानो वीरान्मुद्रावामिनो वदेरि अविगमन्दः सदमित्वा अवामहे पवित्रेस्तो पैष्णवि सवितुर्वाह व्रजाव उद्गुणां यक्षत्रेण पवित्रेण सूर्यस्य रश्मिभिः तस्य देहे पवित्रा भाति पवित्रा भूतस्य जद्गामा पुने तक्षके अम्मम् ओम श्रीमन्महागणाधिपतये नमः ओम लक्ष्मीनारायणाभ्यां नमः ओम उमामहेश्वराभ्यां ओम वाणीहिरण्यगर्भाभ्यां नमः ओम शुचिपुरन्दराभ्यां नमः ओम माता पित्रे चरणकमलेभ्यो नमः ओम इष्टदेवताभ्यो नमः ओम कुलदेवताभ्यो नमः ओम ग्रामदेवताभ्यो नमः ओम स्थान देवताभ्यो नमः ओम सर्वेभ्यो देवेभ्यो नमः ओम सर्वेभ्यो ब्राह्मणेभ्यो नमः ओम सिद्धि बुद्धि सहिताय श्रीमन्महागणाधिपतये नमः इति नमस्कृत्यम् ओम सुमुखश्चैकदन्तश्च कपिलो गजकर्णिकः लम्बोदरश्च विकटो विघ्ननाशो विनायकः धूम्रकेतुर्गणाध्यक्षो बालचन्द्रो गजानिना द्वादशहितानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सङ्कटश्चैव विघ्नस्तस्य न जायते शुक्लाम्बरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अभीप्सितार्थ सिद्ध्यर्थं पूजितो यसुरासुरे सर्वविघ्नहरस्तस्मै गणाधिपतये नमः सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्धसाधिके शरण्ये त्र्यम्बके गौरे नारायणी नमोऽस्तुते सर्वदा सर्वकार्येषु नास्ति तेषां मङ्गलं येषां हृदयस्थो भगवान् मंगलाय स्तनो हरि
तदेव लग्नम सुदिनम तदेव तारावलम चंद्रवलम तदेव लक्ष्मीपतेतेऽङ्घ्रियुगम् स्मरामि तावस्तेजां जयस्तेजां कुतस्तेजां पराजयः येषां मिन्देवरस्यामो हृदयस्थो जनार्दनः विनायकं गुरुं भानु ब्रह्मा विष्णु महेश्वरान् सरस्वतीं प्रणम्यादौ सर्वकार्यार्थसिद्धये सर्वकार्यार्थ सिद्धये गंगत्वेन गुरु नमस्कारं च गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः गुरुभ्यो नमो नमः सद्गुरुभ्यो नमो नमः गुरु नमस्कार।